हरे कृष्णा। भगवत गीता अध्याय 13, प्रकृति पुरुष तथा चेतना। अर्जुना वाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं गेयं च केशव। श्री भगवान वाच इदं शरीरं कौन्तेय क्षेत्रमित्याभिधीयते एतद्यो वित्तितं प्राहु क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मम विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयुर्ज्ञानं यत्तद्ज्ञानं मतं मम। तत्क्षेत्रं यच्च याद्रिक्च यद्विकारी यतच्च यत् सचयो यत्प्रभावच्च तत्समासेन मिश्रिणो। ऋषिभिर्बहुधा गीतं चन्दुभिर्विविधे पृथक् ब्रह्मसूत्रपदे चैव हेतुर्मद्भिर्विनिश्चिते। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चाचेन्द्रियगोचरः। इच्छा द्वेषं सुखं दुःखं सङ्गतचेतनाधृतिः एतत् क्षेत्रं समासेन सविकारमुदार्हितम्। अमानित्वामधं वित्त्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मा विनिग्रह। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरानभिङ्गस्वं पुत्रद्वारा गृहादिषु नित्या च चामतिचित्तत्वं निष्टनिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्याभिचारिणी विविक्तदेशसेवित्वं मरतिर्जानसंसदि। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतद्ज्ञानम् इति प्रोक्तम् अज्ञानं यदत्वन्यथा। क्षेज्ञेयं यत्तत्प्रवक्ष्यामि यद्गात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्त न सदुच्यते। सर्वतः पाणिपादं तत् सर्वतो क्षीशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्ववृच्चैव निर्गुणं गुणभोक्तृच। बहिरन्तच्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात्तदविज्ञेयं दूरस्थं चान्तिके च तत्। अभिभक्तं च भूतेषु विभक्तामेव च स्थितं भूतभर्ति च तद्ज्ञेयं ग्रसिष्णु प्रभविष्णु च। ज्योतिषामापि तज्ज्योतिः तमस पारमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम्। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनादियुभावपि विकारं च गुणं चैव विद्धि प्रकृतिसंभवान्। कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिष्ठो हि भुङ्क्ते प्रकृतिजङ्गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु। उपद्रष्टानुमन्ता च भर्तभोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेस्मिन् पुरुषः पर।
या एवं वित्ति पुरुषं प्रकृतिं च गुणे सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मानि पश्यन्ति केचिदात्मानमात्मना अन्यसाङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवाम् अजानन्तः श्रुत्वान्येभ्यः उपासते तेऽपि चाति तरन्तेव मृत्युं श्रुति परायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावर जङ्गमं क्षेत्रक्षेत्राज्ञ संयोगात् विद्धि भरदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत् स विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समावस्थितमीश्वरं नाहि नंस्तात्मनात्मानं यततो याति परं गतिम् प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं च पश्यति यदा भूतपृथग्भावम् एकस्थमानुपश्यति तथा एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेया न करोति न लिप्यते यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकामिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा पुता प्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् हरे कृष्ण।